श्रीगुरुभ्यो नमः श्री, श्री आपदुद्धारकहनुमत्स्तोत्रम् ॐ अस्य श्रीमदापदुद्धारकहनुमत्स्तोत्रस्य विभीषणिः हनुमान् देवता सर्वापदुद्धारकश्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्यसिद्ध्यर्थे जपे विनियोगः ध्यानं वामेकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारिटङ्कम् दधानमच्छव्यज्ञसूत्रं भजेज्ज्वलत्कुण्डलमाञ्जनेयम् संवीतकौपीनमुदञ्चिताङ्गुलिं समुज्ज्वलन्मौजिमथोपवीतिनं सकुण्डलं लम्बि शिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमो नमः श्रीसीतावियुक्त पत्रितयसंहारिन् आञ्जनेय नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणी प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः संसारसागरावर्तकर्तव्यभ्रान्तचेतसां शरणागतमत्यानां शरण्याय नमोऽस्तु ते वज्रदेहाय कालाग्निरुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये रामेष्टं करुणापूर्णं हनूमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे गजसिंहमहाव्याघ्रचोरभीषणकानने ये स्मरन्ति तेषां नाम नास्ति विपत् क्वचित् सर्ववानरमुख्यानां प्राणभूतात्मने नमः शरण्याय वरेण्याय वायुपुत्राय ते नमः प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभे जयं विभीषणकृतं स्तोत्रं यः प्रयतो नरः सर्वापद्भ्यो विमुच्येतनात्रकार्या विचारणा मन्त्रः मर्कटेशमहोत्साहः सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भो हरे इति विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम् नी प्रयत्नं नच्चिनैते భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి